सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कस्मिंश्चित् ग्रामे काचित् दासी निवसति स्म। सा प्रतिदिनं गृहाणि गत्वा मार्जनपात्रवस्त्रक्षालनादिकं करोति स्म। तस्याः 5-वर्षीयः पुत्रः आसीत्। एकदा कश्चन परमहंस भागवतः चातुर्मासस्य सङ्कल्पं कर्तुम् एतं ग्रामम् आगतः। तस्य आश्रमस्य पालनार्थं ग्रामस्य जनाः इमां दासीं नियोजितवन्तः। सन्तोषेण तया अपि एतत् कार्यम् अङ्गीकृतम्। अग्रिमे दिने उषःकाले तया पुत्रेण सह आश्रमः आगतः। बालं तत्रैव उपवेश्य सा आश्रमस्य स्वच्छताकार्यादिकम् अकरोत्। आश्रमस्य मार्जनं कुर्वत्या दास्या स्वपुत्रं सदाचारः शिक्षितः। वत्स, यदा भागवतः इतः अन्यत्र गमिष्यति तदा त्वम् अत्रैव मा तिष्ठ, तम् अनुगत्य यत्किञ्चिदपि सेवां कुरु इति सा पुत्रम् अवदत्। यदा भागवतः तत्र आगच्छत् तदा अयं सुशीलः बालकः मातुः वचनानि पालयन् तम् अन्वगच्छत्। यत्र यत्र भागवतः गच्छति तत्र तत्र बालकोऽपि गत्वा भागवतः यत् करोति तद् एकाग्रचित्ततया पश्यन् दत्तानि कार्याणि श्रद्धया अकरोत्। एतत् सर्वं प्रतिदिनं कुर्वन् बालकः अस्मिन् कर्मणि लग्नचित्तः अभवत्। 4 मासाः अतीताः। यदा परमहंस भागवतः गन्तुं सज्जः अभवत् तदा अयं बालः विलपनम् अकरोत्। तदा भागवतः बालम् उपेत्य, जगदीशः वासुदेवः सर्वत्र अस्ति, अतः धैर्यवान् भव इति उक्त्वा बालम् आशिषा अनुगृह्य ततः निर्गतः। गच्छता कालेन बालेन भक्तिः, ज्ञानं, वैराग्यं च प्राप्तम्। बालस्य एका एव आप्ता माता कालान्तरे सर्पदंशनेन मृता। यद्यपि माता दिवङ्गता तथापि सः बालः साधारणजनवत् न व्यलपत्। सः मातृवियोगं स्वस्य जीवनस्य दौर्भाग्यमपि न अमन्यत। सः अचिन्तयत्, एतत्तु भगवतः अनुग्रहाय एव, सः एव सर्वेषां बन्धुः इति प्रदर्शयितुं तेन एषा क्रीडा दर्शिता। अहं साम्प्रतं वनं गत्वा भगवतः ध्यानं करिष्यामि इति। ततः सः सत्वरं गत्वा वृक्षस्य अधः उपविश्य ध्यानमग्नः अभवत्। अचिरात् एव तेन भगवतः साक्षात्कारः प्राप्तः। सः एव आगामिनि जन्मनि ब्रह्मदेवस्य मानसपुत्रत्वेन जन्म प्राप्य देवर्षिः नारदः इति ख्यातिं गतः।